अथ तृतीयोऽध्यायः। श्रीशुक उवाच एवमेतन्निगदितम् पृष्टवान्यद्भवान् मम नृणाम् यन्म्रियमाणानाम् मनुष्येषु मनीषिणाम् ब्रह्मवर्चसकामस्तु यजेत ब्रह्मणस्पतिम् इन्द्रम् इन्द्रियकामस्तु प्रजाकामः प्रजापतीन् देवीम् मायाम् तु श्रीकामः तेजस्कामो विभावसुम् वसुकामो वसून् रुद्रान् वीत्यकामोऽथ वीर्यवान् अन्नाद्यकामस्त्वदितिम् स्वर्गकामोदिते सुतान् विश्वान् देवान् राजकामः साध्यान् संसारको विशाम् आयुष्कामोऽश्विनौ देवौ पुष्टिकामयिलाम् यजेत् प्रतिष्ठाकामः पुरुषो रोदसी लोकमातरौ रूपाभिकामो गन्धर्वान् स्त्रीकामोऽप्सर उर्वशीम् आधिपत्यकामः सर्वेषाम् यजेत परमेष्टिनम् यज्ञम् यजेत्यशस्कामः कोशकामः प्रचेतसम् विद्याकामस्तु गिरिशम् दाम्पत्यार्थ उमां सतीम् धर्मार्थ उत्तमश्लोकम् तन्तुम् तन्वन् पितॄन् यजेत् रक्षाकामः पुण्यजनान् ओजः कामो मरुद्गणान् राज्यकामो मनून् देवान् निर्वृतिम् त्वभिचरन् यजेत् कामकामो यजेत् सोमम् अकामः
अकामः पुरुषम् परम् अकामः पुरुषम् परम् अकामः सर्वकामो वा अकामः सर्वकामो वा अकामः सर्वकामो वा मोक्षकाम उदारधीः मोक्षकाम उदारधीः मोक्षकाम उदारधीः तीव्रेण भक्तियोगेन तीव्रेण भक्तियोगेन तीव्रेण भक्तियोगेन यजेत पुरुषम् परम् यजेत पुरुषम् परम् यजेत पुरुषम् परम् एतावानेव यजताम् एतावानेव यजताम् एतावानेव यजताम् इह निःश्रेयसोदयः इह निःश्रेयसोदयः इह निःश्रेयसोदयः भगवत्यचलो भावो भगवत्यचलो भावो भगवत्यचलो भावो यद्भागवतसङ्गतः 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 ज्ञानम् यदा प्रतिनिवृत्तगुणोर्मिचक्रम् ज्ञानम् यदा प्रतिनिवृत्तगुणोर्मिचक्रम् ज्ञानम् यदा प्रतिनिवृत्तगुणोर्मिचक्रम् आत्मप्रसाद उत यत्र गुणेष्वसङ्गः आत्मप्रसाद उत यत्र गुणेष्वसङ्गः आत्मप्रसाद उत यत्र गुणेष्वसङ्गः कैवल्यसम्मतपथस्त्वत भक्तियोगः कैवल्यसम्मतपथस्त्वत भक्तियोगः कैवल्यसम्मतपथस्त्वत भक्तियोगः को निर्वृतो हरिकथासु रतिम् न कुर्यात् को निर्वृतो हरिकथासु रतिम् न कुर्यात् को निर्वृतो हरिकथासु रतिम् न कुर्यात् शौनक उवाच शौनक उवाच शौनक उवाच इत्यभिव्याहृतम् राजा इत्यभिव्याहृतम् राजा इत्यभिव्याहृतम् राजा निशम्य भरतर्षभः निशम्य भरतर्षभः निशम्य भरतर्षभः किमन्यत् पृष्टवान् भूयो किमन्यत् पृष्टवान् भूयो किमन्यत् पृष्टवान् भूयो वैयासकिम् ऋषिम् कविम् वैयासकिम् ऋषिम् कविम् वैयासकिम् ऋषिम् कविम् एतत् शुश्रूषताम् विद्वन् एतत् शुश्रूषताम् विद्वन् एतत् शुश्रूषताम् विद्वन् सूतनोर्हसि भाषितुम् सूतनोर्हसि भाषितुम् सूतनोर्हसि भाषितुम् कथा हरिकतो दर्गाः कथा हरिकतो दर्गाः कथा हरिकतो दर्गाः सताम् स्युः सरसि ध्रुवम् सताम् स्युः सरसि ध्रुवम् सताम् स्युः सरसि ध्रुवम् स वै भागवतो राजा स वै भागवतो राजा स वै भागवतो राजा पाण्डवेयो महारथः पाण्डवेयो महारथः पाण्डवेयो महारथः बालक्रीडनकैः क्रीडन् बालक्रीडनकैः क्रीडन् बालक्रीडनकैः क्रीडन् कृष्णक्रीडाम् यादरे कृष्णक्रीडाम् यादरे कृष्णक्रीडाम् यादरे वैयासकिश्च भगवान् वैयासकिश्च भगवान् वैयासकिश्च भगवान् वासुदेवपरायणः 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 उरुगाय गुणोदाराः उरुगाय गुणोदाराः उरुगाय गुणोदाराः सताम् स्युर्हि समागमे सताम् स्युर्हि समागमे सताम् स्युर्हि समागमे आयुर्हरति वै पुंसाम् आयुर्हरति वै पुंसाम् आयुर्हरति वै पुंसाम् उद्यन्नस्नम् च यन्नसौ उद्यन्नस्नम् च यन्नसौ उद्यन्नस्नम् च यन्नसौ तस्यर्थे यत्क्षणो नीत तस्यर्थे यत्क्षणो नीत तस्यर्थे यत्क्षणो नीत उत्तमश्लोकवार्तया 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 तरवः किम् न जीवन्ति तरवः किम् न जीवन्ति तरवः किम् न जीवन्ति वस्त्राः किम् न श्वसन्त्युत
वस्त्रा किं न श्वसन्त्युत वस्त्रा किं न श्वसन्त्युत न खादन्ति न मेहन्ति न खादन्ति न मेहन्ति न खादन्ति न मेहन्ति किं ग्रामपशवो परे किं ग्रामपशवो परे किं ग्रामपशवो परे श्वविड्वराहोष्ट्रकरैः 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 संस्तुतः पुरुषः पशुः संस्तुतः पुरुषः पशुः संस्तुतः पुरुषः पशुः न यत्कर्णपथोपेतो न यत्कर्णपथोपेतो न यत्कर्णपथोपेतो जातु नाम गदाग्रजः जातु नाम गदाग्रजः जातु नाम गदाग्रजः बिलेबतोरुक्रमविक्रमान्ये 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 न शृण्वतः कर्णपुटे नरस्य न शृण्वतः कर्णपुटे नरस्य न शृण्वतः कर्णपुटे नरस्य जिह्वासति दार्दुरिकेव सूत जिह्वासति दार्दुरिकेव सूत जिह्वासति दार्दुरिकेव सूत न चोपगायति उरुगाय गाताः न चोपगायति उरुगाय गाताः न चोपगायति उरुगाय गाताः भारः परम् पट्टकिरीटजुष्टम् भारः परम् पट्टकिरीटजुष्टम् भारः परम् पट्टकिरीटजुष्टम् अप्युत्तमाङ्गम् न नमेन्मुकुन्दम् अप्युत्तमाङ्गम् न नमेन्मुकुन्दम् अप्युत्तमाङ्गम् न नमेन्मुकुन्दम् शावौ करौ नो कुरुतः सपर्याम् शावौ करौ नो कुरुतः सपर्याम् शावौ करौ नो कुरुतः सपर्याम् हरेर्लसत्काञ्चन कङ्कणौ वा हरेर्लसत्काञ्चन कङ्कणौ वा हरेर्लसत्काञ्चन कङ्कणौ वा बर्हायिते ते नयने नराणाम् बर्हायिते ते नयने नराणाम् बर्हायिते ते नयने नराणाम् लिङ्गानि विष्णोर्न निरीक्षतो ये लिङ्गानि विष्णोर्न निरीक्षतो ये लिङ्गानि विष्णोर्न निरीक्षतो ये पादौ नृणाम् तौ द्रुमजन्मभाजौ पादौ नृणाम् तौ द्रुमजन्मभाजौ पादौ नृणाम् तौ द्रुमजन्मभाजौ क्षेत्राणि नानुव्रजते हरेर्यौ क्षेत्राणि नानुव्रजते हरेर्यौ क्षेत्राणि नानुव्रजते हरेर्यौ जीवञ्छवो भागवताङ्घ्रिरेणुम् जीवञ्छवो भागवताङ्घ्रिरेणुम् जीवञ्छवो भागवताङ्घ्रिरेणुम् न जातु मर्त्यो अभिलभेत यस्तु न जातु मर्त्यो अभिलभेत यस्तु न जातु मर्त्यो अभिलभेत यस्तु श्रीविष्णुपद्या मनुजस्तुलस्याः श्रीविष्णुपद्या मनुजस्तुलस्याः श्रीविष्णुपद्या मनुजस्तुलस्याः श्वसन् शवो यस्तु न वेदगन्धम् श्वसन् शवो यस्तु न वेदगन्धम् श्वसन् शवो यस्तु न वेदगन्धम् तदश्मसारम् हृदयम् बतेदम् तदश्मसारम् हृदयम् बतेदम् तदश्मसारम् हृदयम् बतेदम् यद्गृह्यमाणैर्हरिनामधेयैः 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 न विक्रियेतात यदा विकारो न विक्रियेतात यदा विकारो न विक्रियेतात यदा विकारो नेत्रे जलम् गात्ररुहेषु हर्षः नेत्रे जलम् गात्ररुहेषु हर्षः नेत्रे जलम् गात्ररुहेषु हर्षः अथाभिदेह्यङ्गमनोनुकूलम् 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 प्रभाषसे भागवत प्रधानः प्रभाषसे भागवत प्रधानः प्रभाषसे भागवत प्रधानः
यदा ह वैयासिकिः आत्मविद्या विशारदो यदा ह वैयासिकिः आत्मविद्या विशारदो यदा ह वैयासिकिः आत्मविद्या विशारदो नृपतिं साधु पृष्टः नृपतिं साधु पृष्टः नृपतिं साधु पृष्टः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे तृतीयोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।